प्रदोषस्तोत्राष्टकां शत्यां ब्रवीमि परलोकहितां ब्रवीमि सारां ब्रवीम्युपनिषदग्रदयां ब्रवीमि संसारमुल्बरमसारमवाप्यजन्तोः सारोऽयमीश्वरपदाम्बुरहस्य सेवा येनार्चयन्ति गिरिशां समये प्रदोषे येनार्चितं शिवमपि परमान्ति चान्ये एतत्कथां श्रुतिपुटेन न पिबन्ति मूढा स्ते जन्मजन्मसु भवन्ति नरादरिद्राः ये वे प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो गृहसरोजपूजां नित्यां प्रबद्धधनधान्यकलत्रपुत्रो सौभाग्यसम्पदधिकास्यैव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेशकनकाचितरत्नपीठे नृत्यां विधातुममि वाञ्छति शूलपाणौ देवाः प्रदोषसमये न भजन्ति सर्वे वाग्देवीघृतवाल्लकिशतमुखो वे मुदधत्पद्मजस्थालो निद्राकरो रमा भगवती ज्ञेयपयोगान्विता विष्णुः सान्द्रमदङ्गवादनपटुर्देवा समन्तास्थिताः सेवां ते तमनुप्रदोषसमये देवां मृडानीपतिं गन्धर्वयक्षपतगोवरगसिद्धसाध्यो विद्याधरामरवपराप्सरारां गणाशो येन्ये त्रिलोकनिलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वस्थाः अतः प्रदोषे शिव एक एव पूज्यो अत नान्ये हविपद्मजाद्याः तस्मिन् महेशे विधिने यजमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिगृहे वयोनिन्येन दानाद्यैः सुकर्मभिः अरतो दवेद्यमापन्नः पुत्रस्ते द्विजभामिनी दोषपरिहारार्थं शरणां यान्तु शङ्करम् प्रदोषस्तोत्राष्टकां शत्यां ब्रवीमि परलोकहितां ब्रवीमि सारां ब्रवीम्युपनिषदग्रदयां ब्रवीमि संसारमुल्बरमसारमवाप्यजन्तोः सारोऽयमीश्वरपदाम्बुरहस्य सेवा येनार्चयन्ति गिरिशां समये प्रदोषे येनार्चितं शिवमपि परमान्ति चान्ये एतत्कथां श्रुतिपुटेन न पिबन्ति मूढा स्ते जन्मजन्मसु भवन्ति नरादरिद्राः ये वे प्रदोषसमये परमेश्वरस्य
कुर्वन्त्यनन्यमनसो गृहसरोजपूजां नित्यां प्रबद्धधनधान्यकलत्वपुत्रो सौभाग्यसम्पदधिका सैहेव लोके कैलासशैलभुवने त्रिजगज्जने त्रीं गौरीं निवेशकनकाचितरत्नपीठे नृत्यां विधातुममिवाञ्छति शूलपाणौ देवाः प्रदोषसमये न भजन्ति सर्वे वाग्देवी घृतवाल्लकिशतमुखो वेमो दधत्पद्मजस्थालो निद्राकरो रमा भगवती ज्ञेयपयोगान्विता विष्णुः सान्द्रमदङ्गवादनपटुर्देवा समान्तास्थिताः सेवां ते तमनुप्रदोषसमये देवां मृडानीपतिं गन्धर्वयक्षपतगोवरगसिद्धसाध्यो विद्याधरामरवपराप्सरारां गणाशो येन्ये त्रिलोकनिलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वस्थाः अतः प्रदोषे शिव एक एव पूज्यो अत नान्ये हविपद्मजाद्याः तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिगृहे वयोनिन्येन दानाद्यैः सुकर्मभिः अरतो दवेद्यमापन्नः पुत्रस्ते द्विजभामिनी दोषपरिहारार्थं शरणां यान्तु शङ्कराम् प्रदोषस्तोत्राष्टकाम् सत्यां ब्रवीमि परलोकहितां ब्रवीमि सारां ब्रवीम्युपनिषदग्रदयां ब्रवीमि संसारमुल्बरमसारमवाप्यजन्तोः सारोऽयमीश्वरपदाम्बुरहस्य सेवा येनार्चयन्ति गिरिशां समये प्रदोषे येनार्चितं शिवमपि परमान्ति चान्ये एतत्कथां श्रुतिपुटें न पिबन्ति मूढास्ते जन्मजन्मसु भवन्ति नरादरिद्राः ये वे प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो गृहसरोजपूजां नित्यां प्रबद्धधनधान्यकलत्वपुत्रो सौभाग्यसम्पदधिका सैहेव लोके कैलासशैलभुवने त्रिजगज्जने त्रीं गौरीं निवेशकनकाचितरत्नपीठे नृत्यां विधातुममिवाञ्छति शूलपाणौ देवाः प्रदोषसमये न भजन्ति सर्वे वाग्देवी घृतवाल्लकिशतमुखो वेमो दधत्पद्मजस्थालो
निद्रा करो रमा भगवती ज्ञेयपयोगान्विता विष्णुः सान्द्रमदङ्गवादनपटुर्देवा समान्तास्थिताः सेवां ते तमनुपदोषसमये देवां मृडानीपतिं गन्धर्वयक्षपतगो विवग्गसिद्धसाध्यो विद्याधरामरवपराप्सरारां गणाशो येन्ये त्रिलोकनिलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वस्थाः अतः प्रदोषे शिव एक एव पूज्यो अत नान्ये हविपद्मजाद्याः तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिगृहे वयोनिन्येन दानाद्यैः सुकर्मभिः अवतो दवेद्यमापन्नः पुत्रस्ते द्विजभामिनी दोषपरिहारार्थं शरणां यान्तु शङ्कराम् प्रदोषस्तोत्राष्टकाम् सत्यां ब्रवीमि परलोकहितां ब्रवीमि सारां ब्रवीम्युपनिषदग्रदयां ब्रवीमि संसारमुल्बरमसारमवाप्यजन्तोः सारोऽयमीश्वरपदाम्बुरहस्य सेवा येनार्चयन्ति गिरिशां समये प्रदोषे येनार्चितं शिवमपि परमान्ति चान्ये एतत्कथां श्रुतिपुटेन न पिबन्ति मूढास्ते जन्मजन्मसु भवन्ति नरादरिद्राः ये वे प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो गृहसरोजपूजां नित्यां प्रबद्धधनधान्यकलत्वपुत्रो सौभाग्यसम्पदधिकास्यैव लोके कैलासशैलभुवने त्रिजगज्जने त्रीं गौरीं निवेशकनकाचितरत्नपीठे नृत्यां विधातुममि वाञ्छति शूलपाणौ देवाः प्रदोषसमये न भजन्ति सर्वे वाग्देवीघृतवाल्लकिशतमुखो वे मुदधत्पद्मजस्थालो निद्रा करो रमा भगवती ज्ञेयपयोगान्विता विष्णुः सान्द्रमदङ्गवादनपटुर्देवा समान्तास्थिताः सेवां ते तमनुप्रदोषसमये देवां मृडानीपतिं गन्धर्वयक्षपतगो विवग्गसिद्धसाध्यो विद्याधरामरवपराप्सरारां गणाशो येन्ये त्रिलोकनिलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वस्थाः अतः प्रदोषे शिव एक एव
पूज्यो वतनान्ये हविपद्मजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुवादिनाथाः एष ते तनयः पूर्वजन्मनि वामरोत्तमः प्रतिगृहे वयोनिन्येन दानाद्यैः सुकर्मभिः अवतो दवेद्यमापन्नः पुत्रस्ते द्विजभामिनी दोषपरिहारार्थं सर्वां यान्तु शङ्कराम् प्रदोषस्तोत्राष्टकाम् सत्यां ब्रवीमि परलोकहितां ब्रवीमि सारां ब्रवीम्युपनिषदग्रदयां ब्रवीमि संसारमुल्बरमसारमवाप्यजन्तोः सारोऽयमीश्वरपदाम्बुरहस्य सेवा येनार्चयन्ति गिरिशां समये प्रदोषे येनार्चितं शिवमपि परमान्ति चान्ये एतत्कथां श्रुतिपुटेन पिबन्ति मूढास्ते जन्मजन्मसु भवन्ति नरादरिद्राः ये वे प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो गृहसरोजपूजां नित्यां प्रबद्धधनधान्यकलत्प्रपुत्रो सौभाग्यसम्पदधिकास्तैहेव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेशकनकाचितरत्नपीठे नृत्यां विधातुममि वाञ्छति शूलपाणौ देवाः प्रदोषसमये न भजन्ति सर्वे वाग्देवीघृतवाल्लकिशतमुखो वे मुदधत्पद्मजस्थालो निद्राकरो रमा भगवती ज्ञेयपयोगान्विता विष्णुः सान्द्रमदङ्गवादनपटुर्देवा समन्तास्थिताः सेवान्ते तमनुप्रदोषसमये देवां मृडानीपतिं गन्धर्वयक्षपतगोवरगसिद्धसाध्यो विद्याधरामरवपराप्सरारां गणाशो येन्ये त्रिलोकनिलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वस्थाः अतः प्रदोषे शिव एक एव पूज्यो वतनान्ये हविपद्मजाद्याः तस्मिन् महेशे विधिनेज्यमाने सर्वे प्रसीदन्ति सुवादिनाथाः एष ते तनयः पूर्वजन्मनि वामरोत्तमः प्रतिगृहे वयोनिन्येन दानाद्यैः सुकर्मभिः अवतो दवेद्यमापन्नः पुत्रस्ते द्विजभामिनी दोषपरिहारार्थं सर्वां यान्तु शङ्कराम् प्रदोषस्तोत्राष्टकाम् सत्यां ब्रवीमि परलोकहितां ब्रवीमि सारां ब्रवीम्युपनिषदग्रदयां
ब्रवीमि संसारमुल्बरमसारमवाप्यजन्तोः सारोऽयमीश्वरपदाम्बुरहस्य सेवा येनार्चयन्ति गिरिशां समये प्रदोषे येनार्चितं शिवमपि परमान्ति चान्ये एतत्कथां श्रुतिपुटेन न पिबन्ति मूढास्ते जन्मजन्मसु भवन्ति नरादरिद्राः ये वे प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो गृहसरोजपूजां नित्यां प्रबद्धधनधान्यकलत्प्रपुत्रो सौभाग्यसम्पदधिकास्तैहेव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेशकनकाचितरत्नपीठे नृत्यां विधातुममि वाञ्छति शूलपाणौ देवाः प्रदोषसमये न भजन्ति सर्वे वाग्देवीघृतवाल्लकिशतमुखो वे मुदधत्पद्मजस्थालो निद्राकरो रमा भगवती गेयपयोगान्विता विष्णुः सान्द्रमदङ्गवादनपटुर्देवा समन्तास्थिताः सेवां ते तमनुप्रदोषसमये देवां मृडानीपतिं गन्धर्वयक्षपतगोवरगसिद्धसाध्यो विद्याधरामरवपराप्सरारां गणाशो येन्ये त्रिलोकनिलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वस्थाः अतः प्रदोषे शिव एक एव पूज्यो अत नान्ये हविपद्मजाद्याः तस्मिन् महेशे विधिने यजमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिगृहे वयोनिन्येन दानाद्यैः सुकर्मभिः अवतो दवेद्यमापन्नः पुत्रस्ते द्विजभामिनी दोषपरिहारार्थं शरणां यान्तु शङ्करम् प्रदोषस्तोत्राष्टकम् सत्यां ब्रवीमि परलोकहितां ब्रवीमि सारां ब्रवीम्युपनिषदग्रदयां ब्रवीमि संसारमुल्बरमसारमवाप्यजन्तोः सारोऽयमीश्वरपदाम्बुरहस्य सेवा येनार्चयन्ति गिरिशां समये प्रदोषे येनार्चितं शिवमपि परमान्ति चान्ये एतत्कथां श्रुतिपुटेन न पिबन्ति मूढास्ते जन्मजन्मसु भवन्ति नरादरिद्राः ये वे प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो गृहसरोजपूजां
नित्यां प्रबद्धधनधान्यकलत्वपुत्रो सौभाग्यसम्पदधिका स इहेव लोके कैलासशैलभुवने त्रिजगज्जने त्वीं गोवीं निवेशकनकाचितरत्नपीठे नित्यां विधातुममि वाञ्छति शूलपाणौ देवाः प्रदोषसमये न भजन्ति सर्वे वाग्देवीघृतवाल्लकिशतमुखो वेमुदधत् पद्मजस्थालो निद्राकरो रमा भगवती ज्ञेयपयोगान्विता विष्णुः सान्द्रमदङ्गवादनपटुर्देवा समन्तास्थिताः सेवां ते तमनुप्रदोषसमये देवां मृडानीपतिं गन्धर्वयक्षपतगोवरगसिद्धसाध्यो विद्याधरामरवपराप्सरारां गणाशो येन्ये त्रिलोकनिलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वस्थाः अतः प्रदोषे शिव एक एव पूज्यो अत नान्ये हविपद्मजाद्याः तस्मिन् महेशे विधिने यजमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वजन्मनि वामरोत्तमः प्रतिगृहे वयोनिन्येन दानाद्यैः सुकर्मभिः अवतो दवेद्यमापन्नः पुत्रस्ते द्विजभामिनी दोषपरिहारार्थं सर्वां यान्तु शङ्कराम् प्रदोषस्तोत्राष्टकाम् सत्यां ब्रवीमि परलोकहितां ब्रवीमि सारां ब्रवीम्युपनिषदग्रदयां ब्रवीमि संसारमुल्बरमसारमवाप्यजन्तोः सारोऽयमीश्वरपदाम्बुरहस्य सेवा येनार्चयन्ति गिरिशां समये प्रदोषे येनार्चितं शिवमपि परमान्ति चान्ये एतत् कथां श्रुतिपुटेन न पिबन्ति मूढा स्ते जन्मजन्मसु भवन्ति नरादरिद्राः ये वे प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो गृहसरोजपूजां नित्यां प्रबद्धधनधान्यकलत्वपुत्रो सौभाग्यसम्पदधिका स इहेव लोके कैलासशैलभुवने त्रिजगज्जने त्वीं गोवीं निवेशकनकाचितरत्नपीठे नित्यां विधातुममि वाञ्छति शूलपाणौ देवाः प्रदोषसमये न भजन्ति सर्वे वाग्देवीघृतवाल्लकिशतमुखो वेमुदधत् पद्मजस्थालो निद्राकरो रमा भगवती ज्ञेयपयोगान्विता विष्णुः सान्द्रमदङ्गवादनपटुर्देवा
सान्द्रमदङ्गवादनपटुर्देवा समन्तास्थिताः सेवां ते तमनुपदोषसमये देवां मृडानीपतिं गन्धर्वयक्षपतगो विवग्गसिद्धसाध्यो विद्याधरामरवपराप्सरारां गणाशो येन्ये त्रिलोकनिलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वस्थाः अतः प्रदोषे शिव एक एव पूज्यो अत नान्ये हविपद्मजाद्याः तस्मिन् महेशे विधिने यजमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिगृहे वयोनिन्येन दानाद्यैः सुकर्मभिः अवतो दवेद्यमापन्नः पुत्रस्ते द्विजभामिनी दोषपरिहारार्थं सर्वां यान्तु शङ्कराम् प्रदोषस्तोत्राष्टकाम् सत्यां ब्रवीमि परलोकहितां ब्रवीमि सारां ब्रवीम्युपनिषदग्रदयां ब्रवीमि संसारमुल्बरमसारमवाप्यजन्तोः सारोऽयमीश्वरपदाम्बुरहस्य सेवा येनार्चयन्ति गिरिशां समये प्रदोषे येनार्चितं शिवमपि परमान्ति चान्ये एतत्कथां श्रुतिपुटें न पिबन्ति मूढास्ते जन्मजन्मसु भवन्ति नरादरिद्राः ये वे प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो गृहसरोजपूजां नित्यां प्रबद्धधनधान्यकलत्प्रपुत्रो सौभाग्यसम्पदधिकास्यैव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेशकनकाचितरत्नपीठे नृत्यां विधातुममि वाञ्छति शूलपाणौ देवाः प्रदोषसमये न भजन्ति सर्वे वाग्देवीघृतवाल्लकिशतमुखो वे मुदधत्पद्मजस्थालो निद्राकरो रमा भगवती ज्ञेयपयोगान्विता विष्णुः सान्द्रमदङ्गवादनपटुर्देवा समन्तास्थिताः सेवां ते तमनुप्रदोषसमये देवां मृडानीपतिं गन्धर्वयक्षपतगो विवग्गसिद्धसाध्यो विद्याधरामरवपराप्सरारां गणाशो येन्ये त्रिलोकनिलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वस्थाः अतः प्रदोषे शिव एक एव पूज्यो अत नान्ये हविपद्मजाद्याः तस्मिन् महेशे विधिने यजमाने
सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिगृहे वयोनिन्येन दानाद्यैः सुकर्मभिः अवतो दवेद्यमापन्नः पुत्रस्ते द्विजभामिनी दोषपरिहारार्थं सर्वां यान्तु शङ्कराम्